यन्दते यथा तान्नद्योऽभिसमायन्ति सोरुः सती न निवर्तते एवम् नानासमुत्थानाः कालाः संवत्सरगुश्रिताः अनुशश्च महसश्च सर्वे समवयन्त्रितम् सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरम् विद्यात् तदेव लक्षणे अनभिश्च महद्भिश्च समारूढः प्रदृश्यते संवत्सरः प्रत्यक्षेण नाधिसत्त्वः प्रदृश्यते पटरो विक्लितः पिङ्गः एतद्वरुणलक्षणम् यत्रैतदुपदृश्यते सहस्रम् तत्र नीयते एकगुम् हि शिरो नानामुखे कृत्स्नम् तद्रुतुलक्षणम् उभयः सप्तेन्द्रियाणि जल्पितम् त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यज्जगतन्ते अन्यत् विषुरूपे अहनीत्योरिवासि विश्वाभिमाया अवसि स्वधावः भद्राते पूषन्निहरातिरस्विति नात्र भुवनम् न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमम् विद्यात् एतद्वै संवत्सरस्य प्रियतमगुम् रूपम् योऽस्य महानर्थ उत्पत्स्यमानो भवति इदम् पुण्यम् कुरुष्वेति तमाहरणम्